परमजी शक्तितः 2024 फरवरी मासः सफलः अभवत्। अत एव मासिक परम निवेदनः पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9 परम जी अस्मिन् परम निवेदने स्वस्य दिव्य शक्तिं ददातु। फरवरी मासे मम कृते पितृवाय कृते च लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य सम्यक् उपयोगः करणीयः। पितृवाय प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे सर्वेषां पितृवाय कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यामि। तथा च पितृवाय कृते समयं गृह्णामि। चार्टर्ड अकाउंटेंट इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पितृवाय कक्षायां भागं गृह्णात्। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। फरवरी मासे यत् पत्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अतीव उत्तमं पितृवाय अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्याः। मिशन समृद्धि पितृवाय शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 8 घण्टापर्यन्त जनानां कृते गुड्लक पप्रकार्ड GLPC प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। पितृवाय शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पितृवाय इत्यस्य प्रचारार्थ साहसं ददातु। पितृवाय इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पितृवायकर्ता अस्मि। अन्येषाम् अपि करिष्यामि। फरवरी मासे अस्मिन् शिशिर ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधक शक्तिः च वर्धते। शीत, कोरोना, मलेरिया, डेंग्यू इत्यादयः रोगाः न भवेयुः। यदि आहतः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। अहं मासस्य अन्तिमे रविवासरे रोगनिवारण पितृवाय कक्षायां भागं गृह्णात्। मनः च मम कृते पितृवाय कृते सुखी कुरु। अहं नित्यं परम योगं करिष्यामि। प्रतिदिनं 3 वारं परम योगं च 3 वारं वा अधिकवारं विशेष परम योगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषां निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पितृवाय सार्वजनिक कार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। फरवरी मासे पितृवाय इत्यस्य तार्किक प्रचारार्थ विशेष बुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि। तेषाम् ईश्वरं धर्म प्रति विश्वासं कुर्वन् भवः। परन्तु पितृवाय इत्यस्य शक्तीनां यत्किमपि लम्बितं कार्य
सम्पन्नं भविष्यति, व्याधितः मुक्तिं प्राप्स्यति, आयस्य वृद्धिः च भविष्यति। दैनिक ऑनलाइन P3Y कक्षा P3Y THF अथवा अन्य शाखा चेनलेषु प्रसारितं भविष्यति। राष्ट्रव्यापी अहं सम्पूर्णे विश्वे विपत्तिग्रस्तानां जनानां कृते गुड्लक् पप्रकार्ड् अर्पयिष्यामि, तेभ्यः परमयोगं च पाठयिष्यामि। अहं जनान् P3Y इत्यस्य त्रीणि महान् सूत्राणि वदन् एव भविष्यति। 1. सत्यं P3Y कार्याणि सम्पादयति, न तादृशी विधिः लोके यस्मिन् P3Y शक्तिः न कार्य करोति। 2. पात्रता, प्रामाणिकता, आज्ञापालन, वीरता, हसन भव, मां हसन भवः। P3Y कक्षासु उपस्थिताः भवन्तु, उमरगामं गच्छन्तु। 3. जयघोष, उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु, मया अनावश्यकं क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु, उत्तमं संगतिं प्रदातव्यम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु, परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु, बालकान् सम्यक् मूल्यानि ददातु, सत्यं शिक्षयतु, P3Y शिक्षयतु। अहं प्रतिदिनं कुशलं छात्रं परं निवेदनं पाठयिष्यामि, परं विद्यामन्त्रदीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। P3Y गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु, पितृदोष वास्तुदोष सर्वदोषहरे। पनोति ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारकसङ्गतिः, ऊर्ध्ववायुः, दुष्टात्माः, आर्थिकसमस्याः, दुर्घटना, अग्निः, भूकम्पः, आन्धी, तूफान, प्राकृतिक आपदाः, अतिशीतः, नकारात्मकविचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगाम PDME यात्रा कक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकं भवति। गम्भीरस्थितिः न उत्पद्यते, यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति, कुम्भशक्ति, इच्छापूर्तिशक्ति स्थापिताः अस्ति। उमरगाम P3Y केन्द्र गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक P3Y शक्ति इच्छुक कट्टर P3Y कर्ता परमजी इत्यस्य आदेशानुसार निरन्तरं यात्रां करिष्यति। उमरगाम PDME यात्रा कक्षा फरवरी 11 रविवासरः प्रातः 9 वादने समुद्रतट पितृशान्ति परमयोग, प्रातः 10 वादने PDME केन्द्र कक्षा। उमरगाम P3Y केन्द्र आगन्तु। मोबाइल +918849969887 सूचयिष्यति। अहं P3Y पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। सचिन P3Y ब्रांच केन्द्र स्थापना दिन तथा विद्यार्थी कक्षा फरवरी 4 सायं 4 वादनम्। मासिक शिवरात्रि फरवरी 8, अमावस्या फरवरी 9। महिधरपुरा P3Y ब्रांच केन्द्र स्थापना दिन तथा रोग निवारण तथा बोर्ड विद्यार्थी विशेष कक्षा फरवरी 25 सायं 4 वादनम्। गलेमंडी SMC कम्युनिटी हॉल सूरत। डॉक्टर अजितः यूट्यूबे 2-3 मिनिट् यावत् वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान् अस्ति। अहं तत् पश्यामि। जनवरी मासे अमीक्षा माता
तथा भाविन कंसारा च परमजी जुलूस पितृवाय मेगा प्रचार रैली च आयोजनं कृतवन्तः। मकरसंक्रांति महोत्सवस्य भव्योत्सवस्य आयोजनार्थ सर्वे पितृवाय कर्ता परिश्रमं कृतवन्तः। अहं प्रेरणाम् अपि प्राप्य स्वक्षेत्रे महता धामधूमेन पितृवाय उत्सववर्गस्य आयोजनं करिष्यामि। रमेश वर्मा इत्यादि फरीदाबाद, दिल्ली, बुलंदशहर, नोएडा, देहरादून, पोंटा साहब, देवबंद, मुजफ्फरनगर, मेरठ मध्ये सुव्यवस्थितः पितृवाय प्रचार भ्रमणः कृतवन्तौ। डॉक्टर अजित एवं दलं च उत्तमं प्रचारं कृतवान्। अनेक स्थानेषु पितृवाय कक्षाः उत्तमाः आयोजनः अभवन्। अहम् अपि स्वक्षेत्रे 2 तः 5 दिवसपर्यन्तं पितृवाय प्रचारयात्रायाः आयोजनं करिष्यामि। कल्पवासस्य एतेषु दिनेषु अधिकलाभाय मम योग्यतानुसारं केचन दिवसाः उमरगामे निवसिष्यामि। फरवरी मासस्य प्रारब्ध परमजी भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परमनिवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। पितृवाय कर्मचारिणां सेवां करिष्यामि। तेषां सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। पितृवाय केन्द्रं स्वच्छं च स्थापयिष्यामि। अहं परमजीस्य आदेशम् अनुसृत्य करिष्यामि। वर्तमान समये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थं, रोगमुक्तं, आनन्दितं, पराक्रमी, वीरं, विनयशीलं च मां कुरु। मम फरवरी मासः पितृवाय शक्तिसह श्रेष्ठं भवतु। आवश्यकता अनुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल +91 81 60 711 859 संपर्कं करिष्यति। पप्रवादसम् इच्छा पूर्णता एव अहं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि, अथवा परमजी 1 लीटर् जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा भवति तदा अहं नूतनव्यक्तिं प्रति गुड्लक् पप्रकार्ड् अर्पयिष्यामि। एकम् ऑनलाइन पितृवाय कक्षायां भागं गृह्यात्। पितृवाय वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं पितृवाय अनुभवं वाट्सएप द्वारा 1 तः 2 मिनिट् यावत् प्रेषयिष्यति। अहं पितृवाय परम ज्ञान पत्रिका द्वितीयवर्षस्य प्रथमाङ्कः दैनिक जीवन पितृवाय शक्तिः हिंदी गुजराती मम गृहे तस्य आदेशं करिष्यति। अहम् अस्याः पत्रिकायाः वार्षिक सदस्यतां द्वितीयवर्ष गृह्णामि। इति मासिक परम निवेदनं तस्य फलं च परमजी भवतः समर्पितः।